नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याकृष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं वाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। अत्र समुपस्थिताः अस्माकं शुभचिन्तकाः विद्वांसः संस्कृतक्षेत्रे कृतभूरि परिश्रमाः प्रेष्ठाः अस्माकं छात्रबान्धवाः विशेषतः पारंपरिक शास्त्र अध्ययन अध्यापन कर्मणि दक्षाः आचार्याः अस्मिन् अन्तर्जाले समुपस्थिताः अन्ये सर्वेपि विद्वांसः तपस्विनः सदाचार संपन्नाः आचार्याः ये केनापि रूपेण प्रत्यक्षाप्रत्यक्ष रूपेण संबद्धाः सन्ति तेषां सर्वेषाम् अस्मिन् संस्कृत शौर्यमिति अन्तर्जाले संबद्धाः सन्ति तेषां सर्वेषां विदुषां संस्कृतानुरागिणां तपस्विनां अहर्निशं पारंपरिक शास्त्र संरक्षण तत्पराणां विदुषाम् अहं संस्कृत शौर्यमिति अंतर्जाल पक्षतः सर्वेषां स्वागतम् अहं बिभर्मि व्याहरामि च। भवन्तः सर्वे धन्यवादस्य पात्रविशेषाः येषां साहाय्येन राजकुमार महोदय द्वारा संस्कृत शौर्यमिति प्रचाल्यते। तस्मिन् संस्कृत शौर्ये वैयाकरणभूषणसार ग्रंथं व्याख्यातुम् अहमपि यत्र भवतां समक्षं समुपस्थितोऽस्मि। अतः मम पक्षतः अन्तर्जाल संचालक पक्षतश्च सर्वेषां विदुषां छात्राणां च स्वागतं वर्तते। भवन्तः यथाशीघ्रम् अस्मिन् अन्तर्जाले आगच्छेयुः येन यथाक्रमं यथावसरं यच्चस्माभिः संकल्पितं वर्तते तत्सर्वम् अस्माभिः तत्र इदानीं सम्पाद्यते क्रियते च। विशेषतः भवन्तः सर्वे जानन्ति एव यत् अस्माकं किमस्ति दायित्वं तदनुसारम् अस्माकं कार्यम् अस्माभिः सम्पाद्यते। विशेषतः गतदिने यद्यपि अवसरः आसीत् सोमवासरे मया भूषणसारस्य फलव्यापारयो इति कारिकायाः व्याख्यानं विहितमासीत्। भौमवासरे अकस्मात् मदीयं स्वास्थ्यं समीचीनं नासीत्, ज्वरस्य प्रभावः शरीरे आगतः आसीत्। तस्मात् तत्कारणात् गतदिने मया भूषणसारग्रन्थस्य अध्यापनं नैव विहितं। पुनः भगवद्विश्वनाथः काश्यां विराजते तमां तेषां कृपया तेषां प्रभावेण पुनः अहम् अद्य स्वस्थोऽस्मि। अतः स्वास्थ्य सौष्ठवं लब्ध्वा पुनः भवतां समक्षे अहं प्रसिद्धं ग्रन्थं व्याख्यातुम् अत्र उपस्थितोऽस्मि। विशेषतः भूषणसारग्रन्थः व्याकरणशास्त्रस्य महनीयग्रन्थः। अनेके दर्शनस्य सिद्धान्ताः व्याकरणदर्शनस्य सिद्धान्ताः अत्र प्रतिपादिताः सन्ति। तेषां सर्वेषां दार्शनिकसिद्धान्तानां सम्यक्तया ज्ञानम् अस्माकं भवेत्। तदर्थम् अस्माभिः प्रयासः क्रियते। तत्र सोमवासरे तत्र मया प्रस्तावितः यः विषयः आसीत् फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः इति कारिका विषये तत्र व्याख्यानं मया विहितं। फलव्यापारयोर्धातुः इत्यत्र
या रीतिः तत्र परम्परायाम् आसीत् तस्मिन् विषये मया तत्र सम्यक्तया उपस्थापितम्। अद्यस्माभिः किं करणीयं तदर्थमहं शीर्षकं भवद्भ्यः सर्वेभ्यः कृते तत्र दीयते। तत्र शीर्षकम् अद्य व्याख्यानस्य वर्तते फलस्य स्वरूपविचारः। किञ्च फलस्य स्वरूपविचारानन्तरं यत् प्रस्तावितं प्रतिज्ञातं च वर्तते फलव्यापारयोः, तत्र व्यापारस्वरूपविचारः, तदनन्तरं फलव्यापारयोः धातुवाच्यत्वमस्ति न वा, एतस्मिन् विषये विचारः अस्माभिः संकल्पितो वर्तते। अतः अत्र प्रथमं शीर्षकं वर्तते फलस्य स्वरूपलक्षणविचारः। फलस्य स्वरूपं किमत्र वर्तते तद्विषयकः विचारः। व्यापारस्य कीदृशं स्वरूपं वर्तते शब्दशास्त्रदिशा तद्विषयकः विचारः। तदनन्तरं फलव्यापारयोः धातुवाच्यत्वमस्ति चेत् तदा तत्र प्रामाण्यं किमस्ति, फलस्य केवलं वाच्यत्वे कः दोषः, व्यापारस्य वाच्यत्वे कः दोषः, एतस्मिन् विषये अस्माभिः अनेके विचाराः सन्ति। ते सर्वेपि विचाराः अत्र संकल्पिताः उपस्थापनाय वर्तन्ते। अतः इदानीं क्रमशः अहं वदामि। सर्वप्रथमं तत्र फलव्यापारयोर्धातुः आश्रये तु तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति कारिका सर्वैः तावदवगम्यते, प्रसिद्धेयं कारिका वर्तते। तत्र फले प्रधानं व्यापारः मया उक्तं। द्वितीयं यद्वाक्यमस्ति तद्वाक्यं व्याकरणदिशा यत् प्रसिद्धः शाब्दबोधः तं शाब्दबोधम् उपस्थापयितुं दर्शयितुं च द्वितीयं वाक्यं वर्तते। फले प्रधानं व्यापारः, फलव्यापारयोर्मध्ये कस्य प्राधान्यं वर्तते, तदा फलनिरूपितं प्राधान्यं व्यापारे अस्ति। तस्मात् इदं सिद्धं भवति। अत्र व्याकरणशास्त्रोक्तरीत्या तत्र व्यापारमुख्यविशेषकः शाब्दबोधः ग्रन्थकृन्मते तत्र प्रस्तावितो वर्तते। अतएव प्रथमकारिकायामेव तत्र फले प्रधानं व्यापारः एवं भूता प्रतिज्ञा च ग्रन्थकारेण अत्र कृता अस्ति। फल निरूपितं यत् प्राधान्यं तद्वान् व्यापारः, एतादृशी तत्र प्रस्तावना ग्रन्थकारेण स्वयमेव उपस्थापिता। तत्रापि तिङर्थस्तु विशेषणं, तस्मिन्नेव व्यापारे यथाक्रमं तिङर्थाः विशेषणीभूता भवन्ति। अतः तिङर्थानां विशेषणत्वं फलस्य विशेषणत्वम् एतत् सर्वं प्रतिज्ञाय ग्रन्थकारेण व्यापारमुख्यविशेषकः शाब्दबोधः इति संकल्पितः। अतः अवश्यमेव प्रथमकारिकायामेव किं किम् अस्माभिः करणीयमस्ति समग्रेऽपि धात्वर्थप्रकरणे तदनुसारं ग्रन्थकारेण सर्वमत्र संकल्पितं। प्रथमकारिकायां तत्र फलव्यापारयोः धातुः अनेन वाक्येन प्रस्तावितं। फलं तावत् धात्वर्थः, व्यापारश्च धात्वर्थः। फलं धात्वर्थः अस्ति न वा, फलस्य धातुवाच्यत्व स्वीकारे कः कः दोषः, कः कः लाभः, एतस्मिन् विषयेपि तत्र विचारः स्वयमेव ग्रन्थकारेण प्रस्तावितः। किंच व्यापारस्यापि धातुवाच्यत्वम् अस्ति न वा, केषां मते व्यापारस्य धातुवाच्यत्वं, केषां मते व्यापारस्य धातुवाच्यत्वं नास्ति, तदा कः दोषः, एतस्मिन् विषयेपि सर्वेषां तार्किकानां, मीमांसकानां, अन्येषां सर्वेषां दार्शनिकानां यत्किमपि वैषम्यं वर्तते तस्य सर्वस्यापि वैषम्यस्य उपस्थापनं कृत्वा व्याकरणशास्त्रे कः सिद्धान्तः तस्य सिद्धान्तस्य उपस्थापनाय ग्रन्थकारेण तत्र अग्रिमे कारिकायाम् अग्रिमेव तैः प्रयासः करिष्यते इति। अतएव तत्र आदौ एव तैः प्रस्तावना विहिता अस्माभिः किं करणीयम्। ग्रन्थकारस्य ग्रन्थस्य एतादृशी शैली एव भवति यत् प्रथमे वाक्ये एव तावत् एतत् प्रस्तावनां करोति यत् अग्रे अस्माभिः किं किं करणीयम् अस्ति। एतद्दिशैव तत्र ग्रन्थकारेण उक्तं फलव्यापारयोर्धातुः आश्रये तु तिङस्मृता। यद्यपि समग्रेऽपि भूषणसारग्रन्थे कुत्रापि तिङर्थः पार्थक्येन क्वचित् निरूपितः नास्ति। भवद्भिः अवलोक्यतां सर्वप्रथमं धात्वर्थप्रकरणं, तदनन्तरं लकारार्थप्रकरणं, तिङर्थप्रकरणं कुत्रापि नास्ति। तथापि अस्यां कारिकायां तत्र तिङर्थस्यापि चर्चा ग्रन्थकारेण कृता। तर्हि अवश्यमस्माभिः एवं स्वीकर्तव्यं यत् धात्वर्थ निरूपण प्रसंगे तिङर्थस्यापि निरूपणम् आगमिष्यति। अविनाभावः
तिङर्थस्तु अविनाभाव धात्वर्थ निरूपणाद एव तिङर्थस्यापि निरूपणं भविष्यति अन्यथा समग्रस्य धात्वर्थस्य निरूपणस्य संपूर्तिः सम्यक्तया भवितुं नार्हति। एतद्दिशैव तत्र शाब्दबोधस्य निर्देशः कृतः, फलस्यापि निर्देशः कृतः, व्यापारस्यापि निर्देशः कृतः, कस्य कम प्रति प्राधान्यं तस्यापि निर्देशः कृतः। एतस्मिन् विषये तत्र गतदिने सोमवासरे मया महती चर्चा कृता। तत्र एकः प्रश्नः इदानीम् आगच्छति अस्यां कारिकायां। विशेषतः कदाचित् अहम् अहमदाबाद नगरे भूषणसारग्रन्थं पाठयितुं गतवर्षे अहं गतवान् आसम्। तत्र अनेके आचार्याः तत्र तिष्ठन्तः आसन्। तेषु मध्ये कैश्चित् आचार्यैः अत्र पृष्टमासीत् फलव्यापारयोः इत्यत्र सप्तमी यदि अस्ति तर्हि का सप्तमी, यदि विषय सप्तमी तदा कथं विषय सप्तमी भविष्यति। यतो हि विषय सप्तमी क्रियाम् आश्रित्य भवति, क्रियाम् आश्रित्य विषयतायाः निर्धारणं करणीयम्। आहोषित अन्यः कश्चन उपायः विषय सप्तम्याः कृते अस्ति इति तैः कैश्चित् आचार्यैः तत्र एवं भूतः प्रश्नः उद्भावितः। तस्मिन् काले तत्र मया उत्तरं दत्तं यत् सप्तम्यधिकरणे चेत्याकारकं यत् सूत्रं तस्य सूत्रस्य व्याख्यावसरे शेखरकारेण विषय सप्तम्याः तत्र परिभाषणं कृतमस्ति। शेखरकारेण भगवता नागेशभट्टेन तत्र विषय सप्तम्याः विषये तत्र नागेशभट्टेन लिखितम् औपश्लेषिक अभिव्यापक सप्तम्यर्थातिरिक्त यह सप्तम्यर्थः तत्र सप्तम्यर्थस्य सर्वत्रापि विषयत्वं सप्तम्यर्थः अंगीक्रियते। यत्र औपश्लेषिकी सप्तमी न संभवति, यत्र अभिव्यापकी सप्तमी च न संभवति, एतद् भिन्नस्थलं यत्र कुत्रापि दृश्यते तस्य सर्वत्रापि सर्वस्यापि सप्तम्याः विषयत्वमिति अभ्युपेयम् इति एकं लक्षणं तत्र नागेशभट्टेन सप्तम्यधिकरणे च सूत्रव्याख्यावसरे विषय सप्तम्याः लक्षणं विहितम्। औपश्लेषिका अभिव्यापक सप्तम्यर्थ भिन्नत्वं विषयत्वम् इति नागेशस्य उक्तिः इयं वर्तते। पुनः ताम् उक्तिम् इदानीं स्मरामि, अतः भवतां पुरतः अहम् उपस्थापयामि। औपश्लेषिका अभिव्यापक सप्तम्यर्थ भिन्नत्वं विषयत्वं। तर्हि विषयत्वस्य निर्धारणाय तत्र औपश्लेषिक भिन्नत्वम् अभिव्यापक भिन्नत्वमेव बोध्यं। तत्र का क्रिया अस्ति का क्रिया नास्ति एतस्मिन् विषये चर्चा तत्र वैषयिक सप्तम्याः विषये न करणीया, अपि तु औपश्लेषिकी सप्तमी भिन्नत्वम् अस्ति चेत् तदा विषयत्वम्, अभिव्यापक सप्तमी भिन्नत्वं चेत् तदा विषयत्वं, वैषयिकी सप्तमी तत्र स्वीकर्तव्या इति नागेशभट्टस्य अभिमतिः तत्र वर्तते। कुत्र सप्तम्यधिकरणे चेत् शेखरस्य व्याख्यावसरे। अतः अवश्यमस्माभिः अभ्युपगम्यम् अभ्युपेयं यत्र औपश्लेषिकाभिव्यापक सप्तम्यर्थ भिन्नत्वं विषयत्वम्। अत्र फलव्यापारयोः इत्यत्रापि औपश्लेषिकाभिव्यापक सप्तम्यर्थ भिन्नत्वम् आगच्छति। तस्मात् इयं सप्तमी वैषयिकी सप्तमीति अवश्यमस्माभिः अंगीकार्यम्। एतादृशी तत्र शैली एतादृशं व्याख्यानं नागेशभट्टस्य वर्तते। तदनुसारं तत्र अस्माभिः यत्र व्याख्यायते। किञ्च पुनः तत्र अग्रिमं तावत् जिज्ञास्यं किमस्ति, विचारः कः वर्तते। तदा सर्वप्रथमं फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति आगतं। सर्वप्रथमं कारिकायाः व्याख्यावसरे कारिकायाः निर्माणप्रसङ्गे एवं तद् व्याख्यावसरे आदौ किं पठितमिति जिज्ञासायाम् आदौ फलम् एव आगतं। फलव्यापारयोः इत्यत्र फलम् आगतं वर्तते। सर्वत्रापि व्याकरणशास्त्रे एकां सूचनाम् अहं सर्वेभ्यः प्रयच्छामि। समग्रेपि व्याकरणशास्त्रे कुत्रापि प्राचीनमतं वा स्यात् नव्यमतं वा स्यात् सर्वस्यापि फलस्य प्रतीतिः विशेषात्मना भवति, सामान्यात्मा फलत्वेन फलस्य प्रतीतिः न भवति इति शाब्दिकानां सिद्धान्तः। यथा उदाहरणतया पच धातुः वर्तते, तस्यार्थः विक्लित्तिः व्यापारश्च। ज्वलनादि व्यापारः फूत्कारादि व्यापारः, फूत्कारादि व्यापारजन्या च विक्लित्तिः। तर्हि विक्लित्तौ अपि पच धातु उपस्थाप्यायं विक्लित्तिः, विक्लित्यार्थ निरूपितापि शक्तिः पच धातौ, एवंच व्यापारार्थ निरूपितापि शक्तिः तत्र पच धातौ। खंडशः एकैव शक्तिः इदानीं द्विवचन निर्देशेन खंडशः प्रतीयमाना वर्तते। एक
व्रंतगत फलद्वय न्यायेन इयं शक्ति तावद अवगंतव्या अस्माभिः इति सिद्धान्तः। तर्हि द्विवचन निर्देशेन खण्डशः शक्तिः, तर्हि विक्लित्तावपि उपस्थितिः शक्त्या भवति, विक्लित्तेः व्यापारस्यापि उपस्थितिः तावत् शक्त्या भवति। यदि विक्लित्तिः तावद आगच्छति शक्त्या तदा विक्लित्तिः फलं वर्तते, तत्र फलत्वेन प्रतीतिः भवति शाब्दबोधे विक्लित्तेः आहोसित विक्लित्तित्वेन प्रतीतिः भवति फलस्य शाब्दबोधे। तर्हि पचति इत्यस्य यदा शाब्दबोधः अस्माभिः क्रियते फल निरूपितं विक्लित्ति निरूपितं प्राधान्यं यदा व्यापारे अस्माभिः विवक्ष्यते तदा विक्लित्तेः प्रतीतिः शाब्दबोधे फलत्वेन न भवति अपितु विक्लित्तित्वेन भवति। एतादृशः सिद्धान्तः तत्र सर्वेषां शाब्दिकानां वर्तते। अवश्यम् अभ्युपेयं यतो हि व्यापारस्य कया रीतिः तावत् प्रतीति विषयता कया रीत्या वर्तते, एवंच व्यापारस्य प्रतीतिः कया रीत्या भविष्यति, एतस्मिन् विषये ग्रंथकारः अग्रे तावत् किमपि वक्ष्यति। इदानीं ध्वनिः आगच्छति, भवद्भिः अत्र लिखन्तु, यतो हि तत्र चित्रं मया न दृश्यते, तत्र कारणम् इदानीं विद्युत् गता अस्ति, विद्युत् नास्ति, अकस्मात् विद्युत् इदानीं गतवती वर्तते, अतः भवद्भिः यदि लिख्यते यद् ध्वनिः आगच्छति तदा सम्यक्तया ग्रन्थं विनैव अहं पाठयिष्यामि, यतो हि ग्रन्थः मम समक्षं वर्तते किन्तु विद्युत् नास्ति, अतः द्रष्टुं नैव अहं पारयामि। अतः भवन्तः टिप्पणीं कुर्वन्तु यद् ध्वनिर् आगच्छति न वा। ध्वनिः आगच्छति? राजकुमारः, ध्वनिः आगच्छति। तर्हि इदानीं भवन्तः शृण्वन्तु, यद्यपि यस्मिन् प्रकोष्ठे अहं गृहादेव पाठयामि, यस्मिन् प्रकोष्ठे अहं इदानीं स्थितोऽस्मि, तत्र विद्युत् नास्ति, विद्युत् इदानीं गतवती, तथापि अहं विद्युत् मन्तरैव इदानीं पाठयितुम् इच्छामि। ध्वनिः आगच्छति, अतः अवश्यम् अस्माभिः तत्र पाठनं क्रियते, भवन्तः सर्वे सावधाना भवेयुः। पुस्तकं ग्रन्थमन्तरैव अहं पाठयिष्यामि। इदानीं तत्र अन्धकारः वर्तते गृहे, विद्युत् गतवती, तथापि अग्रिमं यत्किमपि प्रस्ताविकं वर्तते तत्सर्वम् उपस्थापयिष्यामि। सावधाना भवन्तः इदानीं भवन्तु। तत्र मया उक्तं फलव्यापारयोर्धातुः आश्रयेतु तिङ्स्मृता, फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम्। एतस्मिन् विषये तत्र आदौ कारिकायां फलम् आगतमस्ति। फल विषये मया चर्चा कृता। संपूर्णेपि व्याकरणशास्त्रे भवन्तः अपि उद्घाटयन्तु ग्रन्थतत्त्वं, ग्रन्थरत्नं। कुत्रापि कुत्र लिखितं नास्ति यत् फलस्य प्रतीतिः फलत्वेन भवति, किन्तु एकस्यां टीकायां कैश्चित् विद्वद्भिः एवं सम्यक्तया तत्र उक्तं वर्तते, तैः प्रोक्तं यत् फलस्य विक्लित्तेः प्रतीतिः विक्लित्तित्वेन भवति, फलत्वेन न भवति। शाब्दबोधे तादृश्याः प्रतीतेरभावात् यथा व्यापारस्य प्रतीतिः फूत्कारत्वादिना तत्तद् विशेष धर्मेण प्रतीतिः भवति, अनुभवस्य तादृशस्य अनुभवस्य सत्वात् तद्वदेव फलस्य प्रतीतिः विशेषात्मना विक्लित्तित्वेन भवति, न हि फलत्वेन तादृशस्य शाब्दबोधे अनुभवस्य वर्तमानत्वात् तद्वदेव। एतादृशी स्थितिः व्याकरण शास्त्रस्य वर्तते। किंच किन्नाम फलम, फलं किमस्ति, फलपदेन किम् अस्माभिः ग्राह्यं। यतो हि फलस्य चर्चा अस्माकं शास्त्रे बहुत्र तावत् विद्यते। एकं सूत्रमस्ति, स्वरितितः कर्तृभिप्राये क्रियाफले इत्याकारकं सूत्रं, तत्रापि फलस्य चर्चा वर्तते। स्वरितितः कर्तृभिप्राये क्रियाफले, एतस्मिन् सूत्रे फलपदम् उद्देश्य परं वर्तते। उद्देश्यभूतं यद्यदस्ति तत्तत् फलपदेन ग्राह्यम्।
अतएव जम उद्देश्य क्रियायाम प्रवृत्ति तत्फलम तत्सूत्रगतम फलं ग्राह्यम। यम उद्देश्य क्रियायाम प्रवृत्ति तत्फलम यथा पाकम क्षुन् निवृत्तिम उद्देश्य पाक क्रिया क्रियते तदा क्षुन् निवृत्ति ही पाक क्रियायाः फलं वर्तते। यदि क्रिया कर्तारम अभिप्रैति तत्क्रिया या यत् फलं तत्फलं कर्तारम अभिप्रैति आत्मानम अभिप्रैति तदा आत्मनेपदम यत् कर्तारम नाभिप्रैति अन्यम अभिप्रैति तदा परस्मै पदम। एतादृशी स्थिति ही कर्त स्वरितितः कर्तृभिप्राये क्रिया फल फलेति सूत्र घटकीभूतम यत् फल पदम उपात्तम वर्तते तस्य फलस्य इदं लक्षणम स्थिति यत् यम उद्देश्य क्रियायाः प्रवृत्ति ही यथा स्वर्गम उद्देश्य यागादि क्रियास्माभिः क्रियते अतः यागादि क्रियायाः फलं स्वर्गः वर्तते इति। अतः यद् यद् उद्देश्यं तत्तत् फलम् इत्यपि लक्षणं व्याकरण शास्त्रे प्रसिद्धं। किं तादृशमेव फलमत्र ग्राह्यम् आहोस्यत् अन्यत् किमपि फलं ग्राह्यम्। किंच अन्येक्षानधीनेक्षा विषयत्वं फलत्वम् इत्यपि लक्षणं तावत् प्राप्तं भवति। अन्येक्षानधीनेक्षा विषयत्वं फलत्वं यदि एतादृशं लक्षणम् अस्माभिः अंगीक्रियते अन्येक्षानधीनेक्षा विषयत्वं फलत्वं तदा केवलम् इदं लक्षणं सुखादौ गच्छति। सुखम एव अन्येक्षानधीनेक्षा विषयत्वं सुखे वर्तते सुखमेव तादृशं वर्तते यद् अन्येक्षानधीनेक्षा विषयीभूतम्। अतः सुखादौ एव तत्र सुखादीनामेव ग्रहणं फलपदेन ग्रहणं भविष्यति विक्लित्यादीनां ग्रहणं न भविष्यति। यदि यम उद्देश्य क्रियायां प्रवृत्तिः तदा स्वर्गादीनां ग्रहणं भविष्यति विक्लित्यादीनां ग्रहणं न भविष्यति। धात्वर्थ फले फलपदेन विक्लित्यादीनां ग्रहणं न भविष्यति अयमपि दोषः आगमिष्यति। तस्मात् फलपदेन किं ग्राह्यम् एतादृशी तत्र स्थितिः इदानीम् आगता वर्तते। भर्तृहरिरपि ब्रूते यस्यार्थस्य प्रसिद्ध्यर्थम आरभन्ते पचादयः तत्फलं तथा तेषां तर्हि यस्यार्थस्य प्रसिद्ध्यर्थम आरभन्ते पचादयः। भगवान भर्तृहरिरपि ब्रूते यस्य अर्थस्य प्रसिद्ध्यर्थम प्राप्त्यर्थम आरभन्ते पचादयः पचादयः क्रियाः आरभन्ते तत्फलं तु तथा तेषां तदेव फलं तत्र ग्राह्यं वर्तते। यथा स्वर्गादेः प्राप्त्यर्थं यस्यार्थस्य प्रसिद्ध्यर्थं स्वर्गादेः प्राप्त्यर्थम आरभन्ते पचादयः इदानीं यागक्रियायाः आरम्भणं क्रियते। यागक्रियास्माभिः आरभ्यते अतः तस्याः यागक्रियायाः फलं स्वर्गादिः। तस्मात् स्वर्तितः कर्तृभिप्राये क्रियाफले इत्यस्मिन् सूत्रे फलस्य यम उद्देश्य क्रियायां प्रवृत्ति तत्फलं तत्र व्याकरण शास्त्रीयं फलं ग्राह्यं किंतु तादृशं फलम् अत्र ग्राह्यं न वा इति विचारः कर्तव्यः। तत्र यदि तादृशं फलम् अस्माभिः गृह्यते तदा फलं च विक्लित्यादि इत्यादि ग्रंथेन साकं महान् विरोधो भविष्यति। अतएव ग्रंथकारः अत्र शास्त्रे फलपदेन किं ग्राह्यं भूषणसार ग्रंथे फल व्यापारयो इत्यस्यां कारिकायां यत् फलपदम् आगतं तस्य फलस्य स्वरूपं किमस्ति इति जिज्ञासायां ग्रंथकारेण इदानीं प्रतिज्ञां करोति। सः कथयति फलं विक्लित्यादि इति ग्रंथस्य तावत् पंक्तिः वर्तते ग्रंथस्य वाक्यं वर्तते फलं विक्लित्यादि नहि फलम् उद्देश्यभूतमत्र ग्राह्यं न वा अन्येक्षानधीनेक्षा विषयत्वं फलत्वम् इति ग्राह्यम्। एतस्य सर्वस्यापि फलस्वरूपस्य व्यावृत्त्यर्थं तत्र कौण्डभट्टः लिखति फलं विक्लित्यादि फलपदेन विक्लित्यादि रूपं फलं ग्राह्यं फलस्य शाब्दबोधे प्रतीतिः फलत्वेन नहि विक्लित्वत्वेन भवति। एतत् सर्वं निर्धारयितुं ग्रन्थकारः कौण्डभट्टः स्वयमेव इदानीं ब्रूते फलं च विक्लित्यादि। तर्हि यदि फलपदेन विक्लित्यादीनां ग्रहणं कर्तव्यमस्ति तदा तत्रापि फलस्य किं लक्षणं यतोहि फलस्य कीदृशं लक्षणं वर्तते तदा इदानीम् अहं फलस्य लक्षणं पारंपरिकं फलस्य लक्षणम् उपस्थापयामि भवन्तः सर्वे शृण्वन्तु। फलस्य पारंपरिक लक्षणं किं गुरुचरणैः किमध्यापितं किंच कास्याम् अस्माभिः प्राप्तं किंच कास्याम् अभ्यसितं किंच तपसा च अस्माभिः लब्धम् एतत् सर्वम् उपस्थापयितुम् अहं प्रयते।
तत्र ग्रंथकारः कथयति फलं विक्लित्यादि केवलम्, किंतु फलं विक्लित्यादि कथनेन केवलम एतत् निश्चितं भवति फलपदेन विक्लित्यादीनां ग्रहणं कर्तव्यम्, अन्येच्छा नदीनेच्छा विषयत्वमिद इद लक्षणं न ग्राह्यम्, आहोस्यति यमुद्दिश्य क्रियायां प्रवृत्तिः तत्फलं न ग्राह्यम्, एतत् सर्वं तावत् निश्चितं, किन्तु यद् विक्लित्यादेः ग्रहणं तस्यापि लक्षणं किमपि कर्तव्यमेव, न हि लक्षणं विना कार्यं प्रचलति, वस्तुनः सिद्धिः भवति, अतः अवश्यं तल्लक्षणम् अस्माभिः कर्तव्यमिति कृत्वा टीकाकृद्भिः लक्षणं क्रियते। तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थजन्य विशेषता निरूपित प्रकारतावत्वं फलत्वम्, एतादृशं फलस्य लक्षणं तत्र टीकाकृद्भिः व्याख्याकृद्भिः इदानीम् एतादृशं लक्षणं तैः क्रियते, तैः लिखितमस्ति। तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थजन्य विशेषता निरूपित प्रकारतावत्वं फलत्वम्, तत्र तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वम्, एतादृशं लक्षणं। विक्लित्ति इत्यस्य अर्थः शिथिलीभावः, आहोषित अवयव विभागः, अवयव विभाग विशेषः विक्लित्तिः, शिथिलीभावः विक्लित्तिः, एतत् सर्वं तावत् तल्लक्षणं नास्ति, केवलम् अभिप्राय कथन मात्रम्। लक्षणं फलस्य किं वर्तते, लक्षणम् अस्ति तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वम् इति लक्षणम् आगतम् अस्ति। एतस्य लक्षणस्य समन्वयः मया क्रियते। तद्धात्वर्थजन्यत्वे सति यथा विक्लित्तिः फलम् अस्ति, इयं विक्लित्तिः यत् फलपदेन अभिप्रेता वर्तते सा विक्लित्तिः पच धात्वर्थजन्यत्वे, पच धात्वर्थः यः व्यापारः तद् व्यापारजन्यत्वं विक्लित्तौ गच्छति, सत्यन्तम् इदानीं गतम्। तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वं, तर्हि तत्पदेन किं गृह्यते, तत्पदेन तत्र पच धातुः गृह्यते। तत् पच धात्वर्थः विक्लित्यनुकूल व्यापारः, तत्र विक्लित्तौ व्यापारजन्यत्वम् आगतम्, तर्हि तद्धात्वर्थ व्यापारजन्यत्वं विक्लित्तौ वर्तते। तद्धात्वर्थजन्यत्वे सति पुनः तद्धात्वर्थ व्यापारः तन्निष्ठ विक्लित्यनुकूल व्यापारः, तत्र विक्लित्यनुकूल व्यापारे तद्धात्वर्थनिष्ठ विशेषता कुत्र वर्तते, व्यापारे, फूत्कारादि व्यापारे, तादृश विशेषता निरूपित प्रकारता विक्लित्तौ, प्रकारतावत्वं विक्लित्तौ, अतः लक्षणम् इदानीं गतं विक्लित्तौ। तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वम्, एतादृशं लक्षणम् इदानीं पारिभाषिकम्। किन्तु विचारणीयं, यदि इदं लक्षणम् अस्माभिः क्रियते तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वं, तदा वारिधात्वर्थः वर्तते उत्तरदेश संयोगानुकूल व्यापाराभावानुकूल व्यापारः, संयोगानुकूल व्यापाराभावानुकूल व्यापारः वारिधात्वर्थः। भूधातोः अर्थः वर्तते सत्तानुकूल व्यापारः, सर्वैरुच्यते सत्तानुकूल व्यापारः। तर्हि यदि सत्तानुकूल व्यापारः, तर्हि सत्तायां व्यापारजन्यत्वं कथं गमिष्यति, न हि काचित् सत्ता अखंडात्मिका काचित् सत्ता अस्ति, तस्यां सत्तायां व्यापारजन्यत्वं भवितुं नार्हति। यदि कदाचित् सत्ता व्यापारजन्या स्यात् तदा सा सत्तैव नास्ति, सत्ता तु केनापि जन्या नास्ति, जन्या उत्पत्तिः भवति। यदि उत्पत्त्यनुकूल व्यापारः प्रभवति इत्यादौ, घटः प्रभवति, घटः उत्पद्यते, यदा भूधातुः उत उपसर्गक पत धात्वर्थकः उत्पत्त्यार्थकः, तदा उत्पत्तौ तद्धात्वर्थ व्यापारजन्यत्वं गमिष्यति। किन्तु यदा सत्ता भूधातोः अर्थः, तदा तस्यां सत्तायां तद्धात्वर्थ व्यापारजन्यत्वं कथं गमिष्यति इति प्रसंगः। यदि लक्षणं क्रियते तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वं, यदि एतादृशं लक्षणम् अङ्गीक्रियते तदा अव्याप्तिः वर्तते। कुत्र अव्याप्तिः, सत्तायाम् अव्याप्तिः। वारिधात्वर्थः संयोगानुकूल व्यापाराभावः, अयं व्यापाराभावः अत्यन्ताभावः, तत्र अस्मिन् अभावे न तावत् अयम् अभावः केनापि जन्यः, अतः अत्रापि व्यापारजन्यत्वं नास्ति। तर्हि
संयोगानुकूल व्यापाराभावे व्यापारजन्यता नास्ति। भूधात्वर्थ सत्तायामपि केनापि व्यापारजन्यता अत्रापि नास्ति। नहीं केनापि व्यापारजन्या इयं सत्ता अत्रापि जन्यत्वं नास्ति। अतः सत्तायां जन्यत्वस्य जन्यत्व घटितं लक्षणं न गच्छति। तस्मात् अव्याप्तिः अत्र दोषः वर्तते। तद् अस्मिन् लक्षणे अव्याप्तिः कथं फलस्य इदं निर्दुष्टं लक्षणं ग्रंथ टीकाकृद्भिः व्याख्याकृद्भिः उक्तं यद् इदं लक्षणं निर्दुष्टम् अस्ति इति प्रश्नः प्राचीन कालतः एव शब्दशास्त्रे बारं आगच्छति। परम्परानुसारम् उत्तरम् अहं भवतां पुरतः उपस्थापयामि। यदा अहम् अध्ययनावसरे आसं तदानीं कालेपि प्रायः गुरुगृहे विषयद्वयम् आश्रित्य विचारः भवति स्म। एकः विषयः पाक इत्यत्र कथं शाब्दबोधः, द्वितीयः विषयः तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठविशेषता निरूपित प्रकारतावत्वमिति लक्षणे जन्यत्व घटिते लक्षणे सत्तायाम् इदं लक्षणं कथं गच्छति एतस्मिन् विषये तत्र विषयद्वयमाश्रित्य प्रायः विचारः भवति स्म। किन्तु इदानीं सत्ता विषयक विचारः अस्माभिः क्रियते। तत्र गुरुचरणैरुक्तं तद्धात्वर्थ जन्यत्वे सति इत्यत्र जन्यत्वम् आरोपितम् अनारोपितम् उभयं ग्राह्यम्। एवञ्च जन्यता द्विविधा भवति। साक्षात् जन्यत्वं परंपरया जन्यत्वं। जन्यता जन्यत्व प्रयोज्यत्व उभय साधारणी भूता ग्राह्य। पारंपरिकं वदामि अत्यन्तं क्लेशः एतस्मिन् ग्रन्थे। अतएव अहं तत्र बारं एवं सूचयामि यत् सावधानाः भवन्तः भवेयुः। यद्यपि भवन्तः विद्वांसाः सन्ति तथापि बारं कथयामि। काशीस्थं यत् मार्मिकं तत्त्वं तत्तत्त्वम् इदानीम् उपस्थापयितुम् अहं प्रयते। जन्यता प्रयोज्यत्व जन्यत्व उभय साधारणीभूता ग्राह्य। केनापि प्रयोज्यः कश्चित् भवति सोऽपि जन्यः जन्यजन्यः। केनापि साक्षात् जन्यः सोऽपि तावत् जन्यः। तर्हि जन्यत्वेन जन्यः प्रयोज्यः अपि एवञ्च यः जन्यः सः प्रयोज्यः अपि। प्रयोज्य व्यापार जन्यः यथा जन्यं यथा फलं तथैव व्यापार प्रयोज्यमपि फलं। जन्यत्वम् उभय साधारणं प्रयोज्य जन्य उभय साधारणं जन्यत्वम्। यदि उभय साधारणं जन्यत्वं तदा प्रयोजकेन किमपि प्रयोज्यं तत्र प्रयोज्ये या प्रयोज्यता सा प्रयोज्यता क्वचित् परिपाल्यत्व रूपा ग्राह्य अथवा छैमिकी च प्रयोज्यता ग्राह्य। परिपाल्यत्व रूपा प्रयोज्या ग्राह्या सत्तायाम् इदं तु टीकाकृद्भिः उक्तम्। गुरुचरणैर्नोक्तम्, टीकाकृद्भिः उक्तम्। टीकाकृद्भिः उक्तम् अत्र सत्तायां व्यापार प्रयोज्यत्वं परिपाल्यत्व रूपम्। व्यापारेण सत्ता परिपाल्यते। व्यापारेण सत्तायाः परिपालनं भवति। अतः जेन व्यापारेण सत्तायाः परिपालनं सा सत्ता तद् व्यापार प्रयोज्या तत्र परिपाल्यत्व रूपमेव प्रयोज्यत्वं ग्राह्यम्। अतः जन्यत्वं प्रयोज्य साधारणं प्रयोज्यत्व जन्यत्वं प्रयोज्यत्वम् एकमेव एवं रीत्या तत्र तादृशी या जन्यता तत्स्वीकारे सत्तायां न क्षतिः इत्येकम् उत्तरम्। यत्र अस्माभिरुच्यते फलानुकूल व्यापारः आनुकूल्येन अनुकूलत्वेन तावत् जन्यत्वं प्रयोज्यत्वम् उभयविधं ग्राह्यम्। यत्र साक्षात् जन्यत्वं तत्र प्रयोज्यत्वमपि ग्राह्यम्। यदि प्रयोज्यत्वं गृह्यते तदा व्यापार प्रयोज्या या सत्ता तस्यां सत्तायां व्यापार द्वारा तस्याः परिपालनं भवति। अतः तस्यां सत्तायां परिपाल्यत्व रूपं प्रयोज्यत्वं वर्तते। अतः तद्धात्वर्थ जन्यत्व फलस्य लक्षण स्वीकारे न काचित् क्षतिः इति एकम् उत्तरम्।
परिपाल्यत्व रूपम प्रयोज्यत्वम सत्तायाम ग्राह्यम व्यापार द्वारा सत्ता परिपाल्या एतादृशम व्याख्यानम तो सर्वत्र टीकासु विद्यते अनेकैः टीकाकारैः नैकैः टीकाकारैः एवं एतत् सर्वं प्रतिपादितम् किंतु गुरुचरणैः किमुक्तम् छैमिकी रूपी प्रयोज्यता प्रयोज्यत्वं छैमिकं ग्राह्यम् अत्र प्रयोज्यता छैमिकी वर्तते व्यापारः प्राप्ताया सत्ता योगक्षेमः किं यत् प्राप्यते स योगः प्राप्तस्य रक्षणं क्रियते क्षेमः तर्हि सत्ता केनचित् व्यापारेण प्राप्ता तर्हि तेनैव व्यापारेण तस्य क्षेमः क्रियते अतएव तस्यां सत्तायां फले छैमिकी प्रयोज्यता वर्तते तस्य क्षेमस्य सत्वात् अतः छैमिकी प्रयोज्यता सत्तायां वर्तते अतः सापि सत्ता प्रयोज्यत्व विशिष्टा अतः सत्तायां प्रयोज्यत्वं छैमिकं ग्राह्यं छैमिकं प्रयोज्यत्वम् उररीकृत्य तत्र जन्यत्व घटितं यल्लक्षणं फलस्य तल्लक्षणं संघटते न काचित् क्षतिः इति द्वितीयम् उत्तरम् एवञ्च दर्पणकारैः अन्यैः व्याख्याकृतैः तैरुक्तं जन्यत्वम् आरोपितं तेन सत्तादौ नाव्याप्तिः इत्यपि उत्तरं तृतीयम् उत्तरं दत्तम् आरोपितम् अनारोपितम् उभय साधारणं जन्यत्वं ग्राह्यं तर्हि सत्तायां व्यापार जन्यता वास्तविक रूपेण नास्ति किंतु कदाचित् कैश्चित् आरोप्यते जन्यत्वं तत्सत्तायां व्यापार जन्यत्वं सत्तायाम् आरोप्यते विक्लित्यनुकूल व्यापारे जन्यत्वं वास्तविकम् भूतात्वर्थ सत्तायां व्यापार जन्यत्वम् आरोपितम् तो क्वचित् जन्यत्वम् आरोपितम् क्वचित् जन्यत्वम् अनारोपितम् तर्हि आरोपित अनारोपित उभय साधारणं यदा जन्यत्वम् अस्माभिः अङ्गीक्रियते तदा न क्षतिः तदा क्षतिरेव नास्ति इति कृत्वा तत्र आरोपिते जन्यत्वम् आरोपिते सति तद्धात्वर्थ जन्यत्व घटितं जल्लक्षणं तल्लक्षणं सम्यक्तया अत्र संगच्छते न क्षति अतः तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारताशालित्वं प्रकारताश्रयत्वं प्रकारतावत्वं वा यदि फलस्य एतादृशं लक्षणम् अस्माभिः उररीक्रियते तदा न कुत्रचित् दोषः छैमिकी वा प्रयुज्यता ग्राह्या परिपाल्यत्व रूपा वा प्रयुज्यता ग्राह्या इति आरोपिता अनारोपितम् उभयविध साधारणं जन्यत्वं ग्राह्यम् इति त्रीणि उत्तराणि मया अत्र उपस्थापितानि तद्धात्वर्थ जन्यत्वे सति इति सत्यन्त विशेषणे लक्षण घटके एवञ्च इदानीं तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं विक्लित्ति रूपे फले गतम् यतो हि यं विक्लित्तिः पच धात्वर्थ व्यापार जन्या वर्तते तस्मात् पच धात्वर्थ व्यापार जन्यत्वं विक्लितौ सत्यन्तं गतम् एवं तद्धात्वर्थ व्यापार निष्ठा विशेषता तादृश विशेषता निरूपित प्रकारता विक्लितौ प्रकारतावत्वञ्च विक्लितौ तस्माद् विशेष्य दलमपि गतं तर्हि सत्यन्तं विशेषण दलमपि गतं विक्लितौ विशेष्य दलमपि गतम् इति लक्षण समन्वयः तस्मात् फलस्य लक्षणम् इदानीं गतम् यदि भवद्भिः कदाचित् आशंका क्रियते यद् लक्षणे तद्धात्वर्थ जन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वम् एतस्मिन् लक्षणे सत्यन्त निवेशस्य प्रयोजनं किमस्ति आहोषित तद्धात्वर्थ जन्यत्वं फलत्वम् इदमेव लक्षणं क्रियताम् विशेषता तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वम् इति विशेष्य दल निवेशस्य किं प्रयोजनं केवलं तद्धात्वर्थ जन्यत्वं फलत्वम् इति लघुभूतं फलस्य लक्षणं क्रियताम् किमर्थं लंबायमानं बृहत् लंबायमानं लक्षणं संपाद्यते भवद्भिः इति प्रश्नः तदा वक्तव्यम् यदि तद्धात्वर्थ जन्यत्वं फलत्वम् इति उच्यते तदा पतधात्वर्थ संयोगानुकूल व्यापारः पतधात्वर्थः पतति पतति इत्यस्य पतधात्वर्थः संयोगानुकूल अधः देश संयोगानुकूल व्यापारः तेन व्यापारेण जन्यः यथा संयोगः तथा विभागोपि
विभागोपि पत धात्वर्थ व्यापार जन्य, यदि पत धात्वर्थ विभाग जन्य व्यापार तदा तद्धात्वर्थ जन्यत्वम पत धात्वर्थ व्यापार जन्यत्वम यथा संयोगे तथा विभागे भी विभागोपि पत धात्वर्थ व्यापार जन्य सच पत धातु वाच्य नास्ति किंतु तत्रापि पत धात्वर्थ फलत्वेन विवक्षितं भविष्यति लक्षण संगमना किंच यथा संयोगे लक्षणं गच्छति फलस्य तथा अवाच्य विभागेपि पत धातु अवाच्य विभागेपि लक्षणं गमिष्यति अन्यत्र लक्षणं गम्यते तदा अतिव्याप्ति। अतः इष्टे संयोगे लक्षणस्य सत्त्वेपि अनिष्टेपि लक्षण गमनात् अतिव्याप्तिः तस्य अतिव्याप्तेः दोषस्य निवारणाय तत्र विशेष्य दलं दत्तं वर्तते तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं। तर्हि तद्धात्वर्थ पतधात्वर्थः यः व्यापारः तद व्यापारनिष्ठ विशेषता निरूपित प्रकारतावत्वं विभागे नास्ति संयोगे एव। अतः विभागे लक्षणं न गच्छति अतिव्याप्तेः निराकरणम्। अतः पतधात्वर्थ व्यापार जन्य विभागस्य सत्त्वेपि व्यापारनिष्ठ विशेषता निरूपित प्रकारतावत्वं विशेष दलस्य अगमनात् विभागे लक्षणस्य फल लक्षणं न गच्छति तस्मात् न काचित् क्षतिः अतएव विशेष दलम् अत्र दत्तं वर्तते। किंच यदि विशेषण दलं न दीयते केवलमुच्यते विशेषता निरूपित प्रकारतावत्वम् इदमेव लक्षणम् उच्यते तदा कुत्रचित् विशेषता निरूपित प्रकारतावत्वम् एतावन्मात्र फलस्य लक्षण स्वीकारे संयोगे अतिव्याप्ति यत्र धात्वर्थ विभागः तत्र संयोगे अतिव्याप्तिः तत्र अतिव्याप्तिः न स्यात् तदर्थं तद्धात्वर्थजन्यत्वमिति निवेशितं तत्र तद्धात्वर्थजन्यत्वाभावात् संयोगे लक्षणं न गच्छति तस्मात् नातिव्याप्तिः। एवं रीत्या इदानीं सुस्पष्टतया निर्दुष्टम् इदं लक्षणं सुसंपन्नं यत् तद्धात्वर्थजन्यत्वे सति तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारतावत्वं फलत्वम् एतादृशं फलस्य लक्षणम् इदानीं निर्दुष्टं लक्षणं सुसंपन्नं जस्य लक्षणस्य संकेतं करोति कौण्डभट्टः फलं विक्लित्यादि इति इदानीं संकेतयति। तर्हि इदानीं निश्चितं जातं यत् फलस्य लक्षणे संपन्ने धातोः कस्मिन् कस्मिन् अर्थे च शक्तिः मया उक्तमेव द्विवचन निर्देशेन खण्डशः शक्तिः एकैव शक्तिः दुधा इदानीं प्रतीयमाना एक वृन्तगत फलद्वय न्यायेन अत्र खण्डशः शक्तिः अवगन्तव्या तस्य इदमेव फलं यत् फलादीनां पदार्थैकदेशत्वाभावात् स्तोकादीनाम् अभेदेन ग्रामादीनां भेदेन तत्तत्फले अन्वयः संपद्यते अन्यथा पदार्थैकदेशत्वेन अन्वयः न स्यात्। अतः द्विवचन निर्देशेन खण्डशः शक्तिः पृथक पृथक फल निरूपिता पृथक शक्तिः व्यापार निरूपिता च धातौ पृथक शक्तिः तत्र बीजं वर्तते द्विवचन निर्देशः। यद्विवचन निर्देशेन पृथक पृथक शक्तिः अभ्युपेयते प्राचीन मतम् अस्माभिः स्वीक्रियते तदा आधुनिकाः आशंकां कुर्वन्ति संदिहानाः भवन्ति संदेहम् उपस्थापयन्ति कथयन्ति यदि फलस्य धातौ पृथक शक्तिः व्यापारस्य धातौ पृथक शक्तिः तदा गमनं न स्पन्दः एतस्य वाक्यस्य प्रामाण्यं स्यात्। पुनः तद्वाक्यम् अहं कथयामि भवन्तः सावधानाः स्युः जेन सम्यक्तया अवगमनम् अवगतिः स्यात्। गमनं न स्पन्दः इति वाक्यमस्ति किम् इदं वाक्यं प्रामाणिकम् अप्रामाणिकं भवद्भिः इदानीं विचार्यम्। मद्दृष्ट्या इदं वाक्यम् अप्रामाणिकम्
अस्पंद भेदः गमने नास्ति। गमनम स्पंदेव, गमनम अस्पंदेव, अस्पदि किंचित चलने, तरी चलनम किंचित चलनम गमनि गतिः इति उभयोः ऐक्यम्। उभयोः ऐक्ये गमने अस्पंद भेदः कथम स्थास्यति। अतः इदं वाक्यम अप्रामाणिकम गमने स्पंद भेदस्य बाधात्। गमनम नास्पंदः इत्याकारकं वाक्यम अप्रामाणिकम। पुनः कथयामि, गमने अस्पंद भेदः बाधितो वर्तते। अस्पंदो न इत्याकारकः भेदः गमने नास्ति। गमनम तो स्पंद स्वरूपमेव। अस्पदि किंचित चलने इति धातुना स्पंदः, गम्रि गतौ इति धातुना गमनम, गतिः किंचित चलनम एकमेव। व्यापारयोः उभय धातुवाच्य व्यापारयोः ऐक्यम्। अतः सति ऐक्ये परस्परम भेदेव नास्ति। अतः जैः कैश्चित् एवं उक्तम गमनम नास्पंदः तैः सर्वथा मिथ्या उक्तम इदं वाक्यम सर्वथा अप्रामाणिकम। किंतु यदि पृथक शक्तिवाद अस्माभिः अंगीक्रियते प्राचीन मतम, तदा अप्रामाणिकमपि इदं वाक्यम प्रामाणिकम भविष्यति। अप्रामाणिकमपि इदं वाक्यम प्रामाणिकम स्यात्। अतः पृथक शक्तिवादः न स्वीकर्तव्यः। कथम अप्रामाणिकं वाक्यं प्रामाणिकं भविष्यति। तत्र गमनम् इति शब्देन संयोगः अपि भासते, व्यापारोऽपि भासते। संयोगानुकूल व्यापारः गमन शब्देन भासते। यदि गमन शब्देन संयोगानुकूल व्यापारः भासते, किंतु यदि भासते तदा गम धातु उपस्थाप्य संयोगः तन्निरूपिता शक्तिः पृथक् वर्तते। अतः सोऽपि स्वतन्त्रः न तु पदार्थैकदेशः। विशिष्टस्य अनुपस्थापनात् यदि गमन विशिष्ट व्यापारः संयोग विशिष्ट व्यापारः धातुना उपस्थापितः स्यात्, तदा अयं संयोगः फलैकदे पदार्थैकदेशः स्यात्। किंतु पृथक् पृथक् शक्त्या यदि उपस्थापनं भवति, गम धातु शक्त्या संयोगः पृथक् उपस्थाप्यते, गम धातु शक्त्या व्यापारः पृथक् उपस्थाप्यते, तर्हि वृत्त्या उभयोः उपस्थापनात् स्वातन्त्र्यम् उभयत्रापि वर्तते, न परस्परं विशिष्ट वैशिष्ट नियमेन उपस्थापनम्। अतः न पदार्थैकदेशत्वम् उभयत्रापि पदार्थत्वम्। संयोगेपि पदार्थत्वम्, व्यापारेपि पदार्थत्वम्। यदि स्वतंत्र वृत्त्या संयोगस्य व्यापारस्य च उपस्थापनं भवति, तदा अस्पन्दस्य अन्वयः स्वतंत्रे पदार्थे संयोगे क्रियताम्। विशिष्ट शक्तिवादी कथयति, जेषां मते पृथक् पृथक् शक्तिः धातोः नास्ति, जेषां मते शक्तिः विशिष्टे वर्तते, फल विशिष्टे व्यापारे, व्यापार विशिष्टे च फले। अतः इति नागेशाः। किंतु प्राचीन नैयायिकाः फल विशिष्टे व्यापारे केवलं नहीं, व्यापार विशिष्टे फले। अत्रापि भेदः। प्राचीन तार्किकाः वदन्ति फल विशिष्टे व्यापारे, तर्हि प्राचीन वैयाकरण मतापेक्षया प्राचीन तार्किक मते अस्ति भेदः। प्राचीन वैयाकरणाः कथयन्ति पृथक् पृथक् शक्तिः फले व्यापारे च, पृथक् नहीं फल विशिष्टे व्यापारे विशिष्टे शक्तिः। विशिष्ट शक्तिवादिनः के भवन्ति? प्राचीन तार्किकाः। ते कथयन्ति फल विशिष्टे व्यापारे एव शक्तिः। किंतु नागेशः फल विशिष्टे व्यापारे अस्ति शक्तिः इति पक्षं स्वीकृत्य व्यापार विशिष्टे फले इत्यपि पक्षं स्वीकरोति। प्राचीन तार्किक मतापेक्षया एकम अतिरिक्तमपि मतं स्वीकरोति नागेशः। यतो हि कर्मवाच्य स्थले तेषां मते फल मुख्य विशेषकस्य शाब्दबोधस्य
सत्वात् स्वीकाराच्च। अतः पृथक शक्तिवादिनः केवलं प्राचीनाः सन्ति, विशिष्ट शक्तिवादी प्राचीन तार्किकः, विशिष्ट शक्तिद्वयवादी नागेशः। नागेशः शक्तिद्वयं विशिष्ट शक्तिद्वयं, फल विशिष्टे व्यापारे व्यापार विशिष्टे च, कर्तृ प्रत्यय समभिव्यहारे फल विशिष्टे व्यापारे कर्म प्रत्यय समभिव्यहारे व्यापार विशिष्टे फले एतादृशं नर्तनं नागेशस्य। प्राचीनाः तार्किकाः कथयन्ति केवलं फल विशिष्टे व्यापारे विशिष्टे एव शक्तिः। तर्हि पृथक् शक्तिवादः विशिष्ट शक्तिवादः विशिष्टेपि तत्र पक्षद्वयम् इति शक्तिवादः। तर्हि पृथक् शक्तिवादः प्राचीनानां, विशिष्ट शक्तिवादः प्राचीन नैयायिकानां, विशिष्ट शक्तिवादेपि अपरः विशिष्ट शक्तिवादः नागेशस्य। एवं रीत्या त्रयः पक्षाः अत्र कल्पिताः सन्ति। प्राचीन तार्किकाः कथयन्ति प्राचीन वैयाकरणानां संबोध मतं प्रति, प्राचीन वैयाकरणानां यन्मतं तन्मतं प्रति, प्राचीन शाब्दिकान् प्रति ते कथयन्ति यत् गमनं नास्पन्दः, गमनं नास्पन्दः, गमने स्पन्दभेदः न मिलति, अतएव इदं वाक्यम् अप्रामाणिकम्। सर्वेपि नैयायिकाः प्राचीनाः अर्वाचीनाः, सर्वेपि नैयायिकाः एवमेव ब्रुवते यद् इदं वाक्यं सर्वथा अप्रामाणिकं वर्तते। यतो हि स्पन्दं किंचित् चलनं गमनमपि किंचित् चलनम् उभयोः ऐक्यं, सति ऐक्ये स्पन्दभेदः बाधः, अस्पन्दभेदस्य बाधः, अतः इदं वाक्यं सर्वथा अप्रामाणिकम्। किंतु पृथक शक्तिवादिनां मते, दीक्षित प्रभृतीनां, कौंड भट्टाचार्याणां, सर्वेषां प्राचीन शाब्दिकानां मते इदं वाक्यं सर्वथा प्रामाणिकं भविष्यति। कथं? स्वतंत्रवृत्त्या फलस्यापि उपस्थिति सोपि पदार्थः, स्वतंत्रवृत्त्या व्यापारस्यापि उपस्थिति सोपि पदार्थः, न हि क्वचित् पदार्थैकदेशः। तर्हि अस्पन्दभेदः व्यापारे बाधितः किंतु संयोग रूपे फले बाधितो नास्ति। अतः संयोग रूपे धात्वर्थ पदार्थे अस्पन्दभेदस्य सत्वात् गमनं नास्पन्दः इदं वाक्यं सर्वथा प्रामाणिकं भविष्यति। अतः प्राचीन शक्तिवादः पृथक् शक्तिवादः प्राचीनानां समीचीनं नास्ति इति प्राचीन तार्किकानाम् इदम् अभ्युपेयं मतं सर्वथा वर्तते आक्षेपः। कथं वारणीयः, किं करणीयः, प्राचीनाः इदानीं प्रष्टव्याः अस्माभिः। अतः गमनं नास्पन्दः एतस्य वाक्यस्य अप्रामाण्यं प्राचीनानां मते यथा स्यात्, यत् प्रामाण्यं प्राप्तं तस्य निराकरणं यथा स्यात्, तदर्थम् इदानीम् उपायः प्राचीनैः अवश्यं कर्तव्यः। तैः उपायः कृतो न वा एतस्मिन् विषये विचारः श्वः अस्माभिः करिष्यते। अद्य अत्रैव पाठस्य पूर्णताम् अहं समुद्घोषयामि। भवन्तः सर्वेपि अद्य आगताः सन्ति। पुनः अहं सोमवासरे, भौमवासरे, बुधवासरे अहम् आगमिष्यामि अस्मिन् संस्कृत शौर्य नामके अन्तर्जाले। तदानीम् अहं सर्वम् उपस्थापयिष्यामि प्राचीनमतं यत् तेषां मते एतस्य निराकरणं कथं भवति। अतः भवद्भ्यः सर्वेभ्यः आचार्येभ्यः छात्रेभ्यः कृते आशीर्वचांसि अस्माभिः प्रदीयन्ते। साधुवादान् अहं सर्वान् प्रयच्छामि। सर्वेपि
इदानीम् अस्माभिः साधुवादैः विभूष्यन्ते। भवन्तः उत्तरोत्तरम् अस्मिन् अन्तर्जाले आगच्छेयुः। यतो हि पारंपरिक अध्ययनम् अस्माभिः प्रचाल्यते। भूषणसार ग्रन्थः फलव्यापारयोः एतस्मिन् विषये कदाचित् एकमासं यावत् चर्चा मया विहिता आसीत् कुत्रचित् बहिः। गतवर्षेपि वारं वारम् अहं गतवान् व्युत्पत्तिवादं पाठयितुं, भूषणसार ग्रन्थं च पाठयितुं। व्युत्पत्तिवादस्य अभेदान्वयं प्रति अभेदान्वय पर्यन्तं समग्र जया विषये व्याख्यानं मया तत्र विहितं। भूषणसारस्य स्फोट विषयकं शक्ति विषयकं सर्वमपि व्याख्यानं मया तत्र विहितम्। अक्षरशः पंक्तिशः तावद् व्याख्यानं मया तत्र कृतम्। अतः भवन्तः सर्वे अत्र आगच्छेयुः। भवतां वारं वारं स्वागतम् अहं करोमि। भवन्तः सर्वे धन्यवादार्हाः सन्ति। अत्रैव अहं समापयामि। भगवन्तं श्रीरामं च वारं वारं प्रणम्य धन्यवादार्हाः।